भवान् भीष्मश्च कर्णश्च ग्रीवश्च समितिञ्जय अश्वत्थामाविकर्णश्च समुद्रतिस्तथैव च भवान् भीष्मश्च कर्णश्च ग्रीवश्च समितिञ्जय अश्वत्थामाविकर्णश्च समुद्रतिस्तथैव च अन्ये च बहवः शूरामदर्थे दत्तजीविता नानाशस्त्रप्रवरोध शरीरयुद्धविशारद अन्ये च बहवः शूरामदर्थे दत्तजीविता नानाशस्त्रप्रवरोध शरीरयुद्धविशारद अपर्याप्तं तदस्माकं बलमिष्यभीतं पर्याप्तं तेदुमेतेषां बलं भीमाभिरक्षितम् अपर्याप्तं तत् अस्माकं बलमिष्यभीरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमाभिरक्षितम् अन्येषु च सर्वेषु च भागो बसेत विश्वमेवाभिरक्षन्तु भवन्तु सर्व एव हि अयोनेषु च सर्वेषु च भागो अवसेत विश्वमेव अभिरक्षन्तु भवन्तु सर्व एव हि तस्य सञ्जनाय हर्षं कुरु पृथिवीतः सिंहनादं वेदोच्चै ॐ शङ्खं दग्ध्वै प्रोदावान् तस्य सञ्जनाय हर्षं कुरु पृथिवीतः सिंहनादं वेदोच्चै उच्चै शङ्खं दग्ध्वै तातशङ्खश्च भेजश्च पावनपानभोमुखः सशैवाभवानन्द शब्दस्तु मूलभावत् ततः शङ्खः च भेजः च पावनपानभोमुखः शब्द एव उभहानन्द शब्दस्तु मूल अभवत् ततो श्वेतयुक्ते मोदिशेन्द्रौनि स्थितो माधवो पाण्डवश्चैव दिवो शङ्खो प्रोदोधोतु ततः सते युक्ते मदे शैन्द्रौनि स्थितो माधवः पाण्डवो च एव दिवो शङ्खो प्रदोधोतु पञ्चजनं ऋषेशदेवदत्तं धनञ्जय पौन्द्रो तथो महाशङ्खं भीमकर्मा भीमोदार पञ्चजनं ऋषिकेश देवदत्त धनञ्जय पौन्द्रं दग्धो महाशङ्खं भीमकर्मा भीमोदार अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरो नकुल सहदेवश्च सुघोषो मौनिपुष्पको अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिर नकुल सहदेवो च सुघोषो मौनिपुष्पको कश्यश्च पौरवैश्वास शिखुण्डी च महारथ धृष्टद्युम्न विराटश्च सात्यकीश्च पराजितो कश्यप च पौरवैश्वास शिखुण्डी च महारथ धृष्टद्युम्न विराट च सात्यकी च अपराजितो द्रुपदो द्रौपद्याश्च सर्वस्व पृथिवीपते सुभद्रश्च महाबाहु शङ्खान् दध्मुः पृथक् पृथक् द्रुपदो द्रौपदेया च सर्वशः पृथिवीपते सुभद्र च महाबाहु शङ्खान् दध्मुः पृथक् पृथक्